गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतान् संस्मरे नित्यं भेदवाणीं प्रवर्तयेत्। हरि ओं मा गणानान्त्वा गणपति गुं हवामहे, प्रियाणान्त्वा प्रियपति गुं हवामहे, निधीनान्त्वा निधिपति गुं हवामहे। वसो मम आहमजानि गर्भदमा त्वमजासि गर्भदम्। गायत्रे तिष्ठुप् जगत्यनुष्टुप् पङ्क्त्या सह बृहत् श्रिहा ककुसोजेभिः सम्यन्तु द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च षट्पदाः विच्छन्दाजाश्च छन्दाः शोचिभिः साम्यन्तु कृत्वा स्तोमाः सह छन्दस आवृतः सह प्रमारिखयः शब्ददैभ्याः पूर्वेखां पन्थामनुदृशति अन्वाले विरेरथयो नरस्मिन्ना। ॐ जज्जाग्रतो दूरमुदैति दैवं तदु सुखसतदैव दूरङ्गमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पं जेन कर्माण्यपशो मनीखिणो जने कृण्वन्ति विदधे कुधीराः जदपूर्वं च क्षमन्तः प्रजा जानन्तन्मे मनः शिवसङ्कल्पमस्तु। कल्पमस्तो जत् प्रज्ञानमुत चेतो धृतिष जेन कर्माण्य पशो मनीखिणो जने कृण्वन्ति विदधे कुधीराः जदपूर्वं क्षमन्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तो जत् प्रज्ञानमुत चेतो धृतिष ज्योतिरन्तरमृतं प्रजासो जतमान्नरिते किञ्चन कर्म क्रियते। तन्मे मनः शिवसङ्कल्पमस्तो जेनेदं भूतं भुवनं भविगतपरिगृहीतममृतेन सर्वं माजेन जगता तन्तायते सतहोता। तन्मे मनः शिवसङ्कल्पमस्तो जस्मिन् च सामजजुगुङ्खि यस्मिन् प्रतिष्ठिता रथनाभाविवाराः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तो सुखारथिरतवान्निवजन्मनुज्ञानेनीयदेभेतरविर्वाजिनैव यदजिरञ्जविष्टं तन्मे मनः शिवसङ्कल्पमस्तो। हरिः ओं मा सहस्रदीर्घा पुरुषा सहस्राक्षा सहस्र शभोमि गुं सर्वतसर्वात्यतिष्ठदशाङ्गुलं मा पुरुषै वेदगुं सर्वं जदभूतं च उदामृतदोषेशानो जधन्येरातिरोहते तावानश महिमातो जाया शपोरुखः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं त्रिपादोर्द्वौ पुरुखः पादोऽस्येहा भवत् पुनः ततो विग्रामशास्त्र ततो विराट जायत विराजो अधिपूरुखः स जातो अध्यरिजत पश्चात् भूमिमथो पुरः तस्मात् सर्वहुतः संवृतं प्रिगदाब्जं मा पशु ग्राम्याश्च एतस्मादधुना सर्वहुतरिचः सामानि जतनिरे छन्दा कुंसि जतनिरे तस्माद्यजु तस्माद्यजायत तस्मात् तस्मा अजायन्त एके गावो हजतनिरे तस्मात् तस्माज्जाता अजावयः तं जजनं बर्हिः प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यारिकयश्च यत्पुरुषं व्यदधोपरिधावकल्पयन्नामुखं किमस्यासीत् किं बाहो किमोरोपादा ब्राह्मणोऽस्य मुखमासीत् बाहो राजन्यः कृतः ऊरो ददसि यद्वैश्यः पद्भ्यां शूद्रौ अजायत चन्द्रमा मनसो जातचक्षोः सूर्यौ अजायत श्रोत्राद्वायुष प्राण मुखादुनिरजायत। नाभ्या आसीदन्तरिक्षगुं शिष्णौर्द्यौहौ शमवर्तदा पद्भ्यां भूमिधृता स्रोतान् तथा लोका अल्पयन्नायदपुर्घेण विघादेवायज्ञमदन्पद वसन्तोऽस्यासीत्याज्याङ्ग्रेकमैदमा शरद्भिः सप्तास्यासन् परिधयस्ते सप्तसमिधा कृताः देवायज्ञन्तन्वा पुरुषं पशुं मा जतनेन जतनमयजन्त देवास्थानि धर्माणि प्रथमान्यासन्नादेहनाकं महिमानः सजन्त्र यत्र पूर्वे साध्याः सन्ति देवाः तभ्यः संवृतः पृथिव्यैरसाच्च विश्वकर्म समवर्तदाग्रे तस्य तुष्टा विदधतु प्रमेति तन्मर्तस्य देवतमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसा त्वमेव विद्वातिमृतिमेति नान्यः पन्था विद्यते जनाय। प्रजापतिचरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् हतसुभुवना यो देवेभ्यात्पति यो देवानां पुरोहितः पुर्गो यो देवेभ्यो जातो नमो रुचाय ब्रह्मैरुजं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्नाय स्वैवं ब्राह्मणो विद्यात् देवा असन् श्रीश्च लक्ष्मीश्च पत्न्यावहोरात्रे पार्श्वेन सत्राणि रूपमशिनो व्याप्तं मा चुडन्निखाणामुम्मैखाणा सर्वलोक हरिः ओं मा आसुहोऽसि सानो वृषभो न भीमो घना घनः शोभणस्य रिखणीनां मा सङ्क्रन्दनो निमिख एकवीरः सदकुंसेनाजयसागमिन्द्रः सङ्क्रन्दनेनानिमिखेण जुष्णाजुद्गारेण दुष्मनेन दुष्णा तदिन्द्रेण च तत्साद्धं जजुधो नरैगुहसेन विघ्रासैगुहसैः सनिकङ्गविरोधेन सैव इन्द्रो गणेन सगुं सृष्टजि सोमपाबाहो सदिवृधन्वा प्रतिहिता विरसा बृहस्पति परिदीयारतेन रक्षोहान्मिद्रान् अपवाद रञ्जन सेनाः प्रवीणो जुधाजन्न समागमिद्यपितारथानां मा बलविज्ञाय सवीरः प्रवीरः सा स्वान्नाजी सामा अभिवीरो अभिसदवासहो जायै त्रिविन्द्ररथमातिष्ठ गोपिता गोत्रमिदं गोपितं वज्रबाहुं जयन्तमज्वप्रणिन्तमूजसा इमुगुं सजाता अनुवी। सखायो अनुसगुं। तव। तद्वम्मा अभिगोत्राणि सहसागाहमानोदयो वीरः शतमन्युरिन्द्रः दुशपनः पृतनाखाडयद्योऽस्माकगुंसेना अवतु प्रयासन्नेता बृहस्पति दक्षिणाज्ञः पुरहेतु सोमः देवसेनानामभिव्यञ्जतेनाञ्जयन्ति मरुतो जन्तु ब्राह्म इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुताग्गुं सर्तुब्रह्मा महामनसां भुवनशभानां घोघो देवानां जयतामुदस्तात उर्दरिखेमघवन्नायुधान्य सुद्वनां मामना गुंसे उद्वितरहन्वाजिनां वाजिनां धृताना जयतां जन्तु घोघाः तमाकमिन्द्रः श्रमिते कुतुमजे कुतुमाकं जायकवस्ता अस्माकं वीरा उत्तरे भवन्तस्मान् उदेवा अवता हवेगुः अमीखां चित्तं प्रतिलोभयन्ते गृहाणां कण्वपि परैः अभिप्रेः निर्दत्तोकैरण्डैनां त्रस्तमसा सजन्तां मा अवतृषा परावतसर्भ्यै ब्रह्मसकुंसिते रक्षान् मित्रान् प्रपदि सुमामि काङ्कञ्चन क्षिगः प्रेता जयतनारेन्द्रोवः परमेक्षतुग्राव सन्तु भावो नादृग्या यथा सदा असौ जाते नामरुतः परेखामभिदिन ओजसा प्रथमाना ताङ्गुहा तदा ताङ्गूहत तमसापप्रतेन यथा मे अन्यो अन्यन्नदानान्नाजदर्बाणाः सम्पतन्ति कुमारा विशिखा इव तन्नेन्द्रो बृहस्पतिरदितिः सर्वक्षतु विद्वाः सर्वक्षतु मर्माणि ते वर्मणाच्छादयाम् स्वराजामृतेनानुवस्तां मा उरोर्वरेयो वरुणसे कृणोतु जन्तन्त्वानुदेवा मदन्तो हरिः ओम् मा सुभिप्राणबृहद्विवतु सौम्यं मध्वा युर्दातिज्ञापदा वैरोधं मा बाधजोतो यो अविरचित्न प्रजाः पुभोगपुरुधा विराजते उदयञ्जातपेत सन्देवं भान्तिके विसे विश्वाय सूर्यं मा जेनापावक्चक्षसाम्बुरण्यन्तञ्जना अनुत्वं वरुण पश्यसि दैव्यापदर्जुवागतगुंरथेन सूर्यतुदामद्वायं समञ्जाते तं वृन्दायं वेद चित्रन्ते देवानां मा तं वृन्दापूर्वदापि सुते मथा ज्येष्ठदातिं बर्हि खलु कृतृतं मा प्रतीचीनं वृजनन्तो हसेदुनिमासु मानुषदु मा सुञ्जयन्तु मन्यासु वर्धते अयं वेन सोऽस्मिर्गर्भा ज्योतिर्जरा यूरजसोऽभिमाने इममपाकुं सङ्गमे सूर्यस्य सुषन्न पिप्रा मतिभिरिहन्ते चितरं देवानां मुदगादनीकं चक्षुर्मद्रस्य वरुणस्याग्नेः अप्राद्या वा वृतवे अन्तरिक्षकुं सूर्य आत्मा जगतः सुखसा आनविडा वृद्धे स्वश्रीस्वानरः सविता देव अपि यथा युवानो मशथानो विध्वं जगतं विदेमनीखायते कचविद्रहन्नुदगा अभिसूर्यं सर्वं तदिन्द्रदेवसे तरणि विसुतर्तो ज्योतिर्कृतः सूर्या विश्वमाभातिरोचनं मातः सूर्य सदैव त्वं तन्महित्वं मध्याकर्तुरमितदं सञ्जभाराय देतयुक्तार्ता सदस्तदा दाद्रात्रेवा ससरुते तन्मित्रस्य वरुणस्य विचक्षे सूर्यो रूपं क्रीडतेद्यो रूपसे अनन्तमन्यतु सदवाजः कृष्णमन्यद्धरितः संवरन्ति देवणमः असितोर्जपणादित्यमः असे महसे सतो महिमा पनसतीर्धा देव महा अतिपूर्सूर्यसवता महा असि तत्रा देव महा असे मह्ना देवानामसुर्जः पुरोहितो विभुज्योतिर्दाभ्यं मात्रायन्तैव सूर्यं विश्वेन्द्रपक्षता वसूनि जन्मान ओजसा प्रतिभागन्नदेरिमा अधिया देवा उदिता सूर्यशनिर्गुं हसः विवृता निर्पत्याता तन्नो मित्रो परुणो मान महन्ता मा वरुणो मा महन्तामते सिन्धो उत्तदे पृथिव्य उदद्योः आकृष्णेन रजसा वर्तमानो निवेशेन मृतं मर्त्यं च हिरण्येन सविता तेन देवो जाति भुवनानि विश्यान्नाः हरिः ओं मा भूर्भुवः स्वः नमस्ते रुद्रमन्यव उतो दैखवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवातनूरघोरा पापकानसन्वासन्तमयागिरिसन्ता विशाखसेः जामि गुङ्गिरिसन्तः से विवर्गसवे शिवाङ्कृततां कुर्मा पुरुषं जगदा शिवेन वचसा त्वा गिरिसाक्षावदामते जधानः सर्वजगति स्वपुं सुमना असदा अधिवोचदुग्धा प्रथमो दैव्योऽभिकक महीषु सर्वाञ्जं भय सर्वासु यातु धान्यो धरातिः परासु वा। असौ यस्ताम्रो अरुण उपगुरुः सुमङ्गलः जे चैन गुं रुद्रा अभितो दिक्षुदाः सा सो वैखा गुंहेडै असौ यो भद्रपति नीलग्रीवो विलोहितः उदयनां गोपा अदृशन्नदृशन्नुदहार्यः सदृशो क्रीडयाति नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अधोजे अशुश्रुवानो हन्तिभ्यो करन् प्रमुञ्च धन्वन सविवैराग्नजां मायाशते हसैक्वाः परादा भगवोपविचन्धनो गप्रदिनो विशल्यो बाणवा उदाहरे सन्न्यसजायवावृषनिखङ्गदेः जातेः धर्मे दृष्टमासे बभूवते धनोते आस्मान् विश्वतक्म्या परिभुजा परिते धन्वनो हेतिर्स्मान् विडक् विशुदा अधो इग्वारे अस्मन् निधेहितममा अवतत धनुषुगुं सहस्राक्षसदे कुते निशय शल्यानां मुखा शिवो नः सुमना भवान् नमसायुधायानातताय धिक्लवे उभाभ्यामुक्ते नमो बाहुभ्यं तव धन्वने मानो महान्तमुदमानो अर्भकं मानो क्षन्तमुदमानो क्षितं मां मानो वधेः पितरं मोदमातरं मानः प्रियास्तन्वो रेखामानसो वेदनाय मानाय विमानो गोकुमानो सवे गुरे रेखामानो वीरानुद्भामिनोपधीर्यभिमन्तः सदविद्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमो सकृतिराय गणपतीनां पतये नमो नमो हरिकेशायोजने पुष्टानां पतये नमो नमो बबलुसायभ्याधिनीनां पतये नमो नमो भस्य हेते जगतां पतये नमो नमो रुद्राय दताय क्षेत्राणां पतये नमो नमः सूताय अन्ते पराणां पदे नमो नमो रोहिताय समुदाय भिक्षाणां पतये नमो नमो भुवन्ते वारिहृदाय उगदीनां पतये नमो नमो मन्त्रिणे वाणिज्याय कक्षाणां। देवानां पतये नमो नमः। क्षय भ्रोकाय क्रन्दय देवतीनां पतये नमो नमः। कृष्णाय धावते सद्मनां पतये नमो नमः। समानाय दिव्यादिना व्यादिनां पतये नमो नमो। निखङ्गिणे ककुभाय सेनानां पतये नमो नमो। निचेरवे परिचराय अरण्यानां पतये नमो नमो। वञ्चते परिवञ्चते नाम पतये नमो नमो। निखङ्गिणे कुमदे तत्कराणां पतये नमो नमः। त्रिकाय भ्यो जिगाकुं सद्मुकृतां पतये नमो नमो। शिवद्भ्यो रक्तञ्चर्द्भ्यो विकृन्दानां पतये नमः। नमः उग्रे ग्रे ग्रे पतये नमो नमः। इकुमनिभ्यो धर्माय विच्चभो नमो नमः। आतन्वानेभ्यः प्रधानेभ्यो विच्चभो नमो नमः। आयचद्भ्यो चद्भ्यो नमो नमः। वृद्धिचद्भ्यो वृद्धिवच्चभो नमो नमः। स्वपद्भ्यो जागृद्वच्चभो नमो नमः। शयानेभ्य आसीने विच्चभो नमो नमः। तिष्ठयो धावद्विच्चभो नमो नमः। सभाभ्यः सभापतिविच्चभो नमो नमो। स्वेभ्यो सपतिविच्चभो नमो नमः। आभ्यादिनुभ्यो विद्यन्ति विच्चभो नमो नमः। उग्रावत्रपुंहदे विच्चभो नमो नमो। गणेभ्यो गणपतिश्चवो नमो नमो। भ्रातेभ्यो भ्रातपतिश्चवो नमो नमो। कृतेभ्यो घृतपतिविच्चभो नमो नमो। विरोपेभ्यो विश्वरूपे विच्चभो नमो नमः। सेनाभ्यः सेनानि विच्चभो नमो नमो। रथिभ्यो अरथे विच्चभो नमो नमः। चन्द्रभ्यः सङ्ग्रहेति विच्चभो नमो नमो। महद्भ्यो अर्भके विच्चभो नमो नमः। नमत्तचद्भ्यो रथकारे विच्चभो नमो नमः। कुलालेभ्यः कर्म कर्मणेश्चवो नमो नमो नमो। निखादेभ्यः पुञ्जिषे विच्चभो नमो नमः। स्वनिभ्यो मृगविच्चभो नमो नमः। स्वभ्यः स्वपति विच्चभो नमो नमो। भवाय च रुद्राय च नमः। सर्वाय च पद्मदये च नमो। नीलग्रीवाय च सिद्धिकण्ठाय च नमः। कपर्दिनेर्पिबुधकेताय च नमः। साक्षाय च सदधने च नमो। गिरिशयाय च दिविष्टाय च नमो। मेषुष्माय च कुमदे च नमो। हतवाय च वामनाय च नमो। बृहते च बर्हीयसे च नमो। वृद्धाय च समृद्धे च नमो। न्याय च प्रथमाय च नमः। आसवे च अधिराय च नमः। शीघ्राय च सेव्याय च नमः। रम्याय च अपस्मन्याय च नमो। नाधेयाय च दीप्याय च नमो। ज्येष्ठाय च कनिष्ठाय च नमः। पूर्वजाय च अपरजाय च नमो। मध्यमाय च अपगल्भ्याय च नमो। जगन्याय च बुधन्याय च नमः। शोभ्याय प्रसर्याय च नमो। याम्याय क्षेम्याय च नमः। श्लोक्याय च अपस्मन्याय च नमः। पर्याय कल्याय च नमः। मन्याय च कक्षाय च नमः। सर्वाय च सभाय च नमः। आसुकीडाय च सुरथाय च नमः। सूराय च भेदिने च नमो। भेदिने च कवचने च नमो। भरमणे च पर्वतमे च नमः। श्रद्धा श्रद्धेनाय च नमो। गौतम्याय च अन्याय च नमो। दिग्रवे च परमिशाय च नमो। निखङ्गणे च कुदन्नमति खडे खवे च आयुधने च नमः। स्वायुधाय सुधन्वने च नमः। सुधियाय च नमः। काट्याय च निप्याय च नमः। कुल्याय सरस्याय च नमो। नादयाय च निप्याय च नमो। ज्येष्ठाय कनिष्ठाय च नमः। पूर्वजाय च अपरजाय च नमो। भ्याय च अपकल्भ्याय च नमो। जगन्याय च बुधियाय च नमः। शोभ्याय प्रसर्याय च नियाम्याय क्षेम्याय च नमः। श्लोक्याय च अपसन्याय च नमो। उर्वर्याय च कल्याय च नमो। अन्याय च कक्षाय च नमः। सर्वाय च प्रथमाय च नमः। आसुकेडाय च सुरधाय च नमः। सूराय च भेदने च नमो। विल्विने च कवचने च नमो। भरमणे च परोधमे च नमः। श्रुताय च श्रुसेनाय च नमो। दुन्दुभ्याय च हनन्याय च नमो। दिगडवे च प्रमिशाय च नमो। निखङ्गणे च कुदुन्नमति खडे खवे च आयुधने च नमः। सायुधाय।